हरि ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 14. दिनं 44तमः श्लोकः। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमाम्। अत्र पदच्छेदः। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके अनियतं वासः भवति इति अनुशुश्रुम। अत्र वस्तुतः पाठभेदः दृश्यते। तत्र नरके नियतम् इत्यत्र क्वचित् नरके नियतम् इति स्वीक्रियते, क्वचित् नरके अनियतम् इत्यपि स्वीक्रियते। अतः उभयतः अपि अर्थः गम्यते इति कारणेन अत्र पाठभेदः अपि अङ्गीक्रियते। अतः अत्र उत्सन्नकुलधर्माणां मनुष्याणां तत्र अनुस्वारसन्धिः, पुनः मनुष्याणां जनार्दन तत्रापि, अनन्तरम् अनियतं वासः तत्र पुनः अनुस्वारसन्धिः, वासो भवति इत्यत्र विसर्गस्य उत्वे तत्र गुणसन्धिः भवति, अतः वासो भवति इति रूपम्। भवति इति इत्यत्र भवति इति इत्यत्र सवर्णदीर्घसन्धिः भवति। पुनः इत्यनुशुश्रुम इत्यत्र पुनः यणादेशसन्धिः भवति। ततः परम् अत्र यदि पाठभेदः स्वीक्रियते नरके नियतम् इत्यत्र नरके अनियतम् इति यदि स्वीक्रियते तदानीं पुनः पूर्वरूपसन्धिः भवति, अपरत्र सन्धिः नास्ति। अयमेव अत्र सन्धिविचारः। अनन्तरं पदपरिचयं पश्यामः चेत् उत्सन्नकुलधर्माणाम्, अत्र कुलस्य धर्मः कुलधर्मः, अत्र वस्तुतः कुलानां धर्मः कुलधर्मः। अत्र पुनः उत्सन्नकुलधर्म, उत्सन्न नाम नष्टः इति, नष्टम् इत्येव अर्थः तत्र उत्सन्नशब्दस्य। उत्सन्नः कुलधर्मः यस्य सः इति उत्सन्नकुलधर्मः इत्युक्ते यः अथवा यस्य कुलधर्मः नष्टः तेषाम् इति उत्सन्नकुलधर्माणाम्। अयं शब्दः तु मनुष्याणाम् इत्यस्य विशेषणं भवति। स मनुष्यः कीदृशः मनुष्यः? उत्सन्नकुलधर्मः मनुष्यः सः, तथा अर्थः भवति। पुनः मनुष्याणां सरलः अर्थः एव अत्र। अनन्तरम् अनुशुश्रुमा इत्येतत् पुनः शृणोति इत्यस्य धातुः शु अस्ति, तस्य लिट्लकार उत्तमपुरुष बहुवचनरूपम् अनुशुश्रुमा इति। वयम् अनुशृणुमः इति वर्तमानकाले, तस्य लिट्लकारे भूतकाले अनुशुश्रुमा इति रूपम्। अस्तु, अग्रे अन्वयं पश्यामः चेत् हे जनार्दन इति तत्र सम्बोधनारूपं कृष्णं प्रति इदं वाक्यं भवति इति अर्थः। अत्र क्रियापदम् अनुशुश्रुम इत्युक्ते वयं श्रुतवन्तः इति अर्थः। अत्र किम् इति वयं श्रुतवन्तः, तत् किमपि तत्र उक्तं, तथा वयं श्रुतवन्तः इति अर्थः। अत्र अनुशुश्रुमा इत्युक्ते वस्तुतः अनुश्रुतवन्तः इत्येव तत्र अर्थः। अनुश्रुतवन्तः इत्यनेन वयं परम्परया वयं ज्ञातवन्तः, अथवा वेदात् अथवा श्रुतिभिः स्मृतिभिः वयं ज्ञातवन्तः श्रुतवन्तः इति तत्र वस्तुतः अर्थः। अत्र किम् इति वयं श्रुतवन्तः इत्युक्ते अत्र पुनः एकं वाक्यं भवति, उत्सन्नकुलधर्माणां मनुष्याणां नरके अनियतं वासः भवति इति श्रुतवन्तः। अत्र वाक्यम् एकवारम् अवलोकामहे। तत्र भवति इति क्रियापदं किं भवति? वासः भवति। केषां वासः? अत्र मनुष्याणां वासः भवति। ते मनुष्याः कीदृशाः सन्ति? उत्सन्नकुलधर्माः सन्ति ते मनुष्याः, इत्युक्ते तेषां मनुष्याणां कुलधर्माः नष्टाः सन्ति, तादृशानां मनुष्याणां वासः भवति। तादृशानां मनुष्याणां वासः कुत्र भवति? नरके भवति।
सो नरके तादृशानां नष्टकुलधर्माणां मनुष्याणां वासः भवति इति तत्र अर्थः। पुनः अत्र कथं भवति तद् सः वासः कथं भवति इति चेत् अनियतं वासः भवति। अत्र अनियतम् इत्येतत् तु नियतम् इत्यस्य अर्थः फिक्स्ड् इति अर्थः भवति। अनियतम् इन्डेफिनिट्, इट् इस् सम्थिङ्ग् विच् इस् नाट् फिक्स्ड्। सो अनियतं नाम अनियतं कालं नरके वासः भवति इति अत्र अर्थः। सो येषां कुलधर्माः नष्टाः भवन्ति तेषां वासः नरके अनियतं कालं भवति, तन्नाम निरन्तरं तेषां वासः नरके एव भवति इति अर्थः। इदानीं तत्र पाठभेदं वयं स्वीकुर्मः चेत् नरके नियतं वासः भवति इत्यत्र तेषां मनुष्याणां वासः नरके नियतं भवति। नियतं नाम तत्र निश्चितं भवति, निश्चयेन भवति इति अर्थः। तत्र सर्टेन्ली इट् happens। सो तथा अर्थः भवति। अतः उभयतापि अत्र अर्थः गम्यते। अतः एवम् उत्सन्नकुलधर्माणां मनुष्याणां नरके अनियतं वासः भवति इति वयम् अनुशुश्रुम इति वयं श्रुतवन्तः इति अर्जुनः वदति। अत्र वस्तुतः विशेषः कः इत्यत्र वयम् इत्यनेन तत्र कृष्णः अपि भवति। अत्र कृष्णस्यापि तत्र योगः भवति इति ज्ञेयम्। अत्र कृष्णमपि योजयित्वा एव अर्जुनः एतादृशं वदति। अस्माकं निरन्तरं वासः तत्र नरके भवति इति सः वदति। Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.